ओम श्री परमात्मने नमः। श्रीमद्भगवद् गीता अथ प्रथमोऽध्यायः। अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकन्तु विशिष्टाये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्। ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैव्याभ्यहन्यन्त सशब्दस्तु मुलोऽभवत्। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां
हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यम् इदमाह महीपते सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्य स्थितान् पार्थः पितॄनत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगाः सुखानि च राज्यं भोगाः सुखानि च तयिमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा ये तान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुम् धार्तराष्ट्रान् स्वबान्धवान्
स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप् यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षय कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथन्न कथन्न ज्ञेयमस्माभिः बिः पापादस्मान्निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरको नरके नियतौ वासः भवतीत्यनुशुश्रुम अहो बत महत्पापम् कर्तुव्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापम् शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। Very nice, Vani. Only few places. I didn't hear that first sloka, first pada. Okay. धर्मक्षेत्रे कुरुक्षेत्रे मम वेतायुयुत्सवः. It's not Mama Veta, it is Samaveta. Okay. Next, 13th sloka, second pada. ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः. Panavanaka. Vanaka. Okay? Okay. Next, third pada. Same sloka, third. सहसैव्याभ्यहन्यन्त. It's not Vya. Saivya, it is not Saivya. It is Saiva. Sahasaivaabhyahanyanta. सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत्. Okay. Next, 21st sloka, 21. In between, there is Arjuna Uvacha is there. You missed that one. Oh, okay. Can you recite? हृषीकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच
सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत. Okay. Next is 26th sloka, second pada. श्वशुरान् सुहृदश्चैव No, second, सेनयो 26th shloka bhagini. 26. Tatra pashyat. Okay. तत्र पश्य स्थितान् पार्थः पितॄनथ पितामहान् आह Previously, you missed that Mahaprana. Pitrunatha Pitamahan, you said. Okay. It is Pitrunatha Pitamahan. Okay. Okay. Next, 38th sloka, third pada. कुलक्षयकृतं दोषं Ksha प्रप is, what to say that? It's a samyukta akshar. Ksha is samyukta akshar. You need to say dvitvan there. Kulakshaya. Okay. Kri is not a samyukta akshar. You should not say dvitvan there. Okay. Previously, you missed that kulakshaya. Okay. Okay. Kulakshaya, you said. Okay. Can you recite? कुलक्षयकृतं दोषं Yes. 43rd sloka, first pada. दोषैरेतैः कुलघ्नानां Retaih. Ich sound should come there. Visarga, for visarga. Okay. Can you recite? दोषैरेतैः कुलघ्नानां. Okay. Okay, Bagni. You are not audible, Radha Bhagini. Now, Bhagini? Yeah, you are audible, Bhagini. Okay. So, fifth shloka, first pada, Bhagini. धृष्टकेतुश्चेकितानः काशीर्. Correct. Then 39th shloka, first pada. कथन्न ज्ञेयमस्माभिः पापादस्मान् He should be heard. Kathannagneyam कथन्न ज्ञेयमस्माभिः. Okay. Then 47th shloka, fourth pada. विसृज्य यश Continue. Visrajya. विसृज्य यशशरं चापम्. Visrajya sasharan chapam. Yes. Okay. विसृज्य सशरं चापं शोकसंविघ्नमानसः. Savvigna. You are missing the anuswara rule there. Savvigna. संविघ्न. Okay. Savvigna. Half word should be heard. Savvigna. Okay. Okay. That's it, Bhagini. धन्यवादः. धन्यवादः. Kamala Bhagini, you can start. नमस्ते भगिनी. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः. अर्जुन विषाद योगः. धृतराष्ट्र Bagni, 1 minute, Bagni. Can you adjust your camera? You are not visible. Yes. Okay. Thank you. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः.
अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादौ विनद्योच्चैः शङ्खं दद्मो प्रतापवान् ततः शङ्खाश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काशश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथो व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युत
यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो वृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं स्वमुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखानि च तयिमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुरः पौत्राः शालाः सम्बन्धिनस्तथा एतान् न हन्तुमिच्छामि न तोऽपि मधुसूदन अपि त्रैलोक्य राज्यस्य हेतुः किं नो मही कृते निहत्य धार्तराष्ट्रान् का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव
कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुव्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामः प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। Nice, Bhagini. But you missed Mahapranas in many places, Bhagini. You Okay. have to stress more. Okay. Okay. Can you recite first sloka, first pada? Title, can you recite, Bhagini, first? Title. Title. ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता It is Shri, Bhagini. You are saying Shri. It is Shri. Srimad Bhagavad Gita. Okay. श्रीमद्भगवद्गीता Hmm. अथ प्रथमोऽध्यायः Prathamo. You are saying Prathamo. Okay. प्रथमोऽध्याय Mahaprana. अथ प्रथमोऽध्यायः Hmm. अर्जुन विषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे Dharma. They are also missing Mahaprana. Dharma Kshetre Kurukshetre. धर्मक्षेत्रे Dha. कुरुक्षेत्रे Mahaprana, Bhagini. You have to stress it little more. Okay. धर्मक्षेत्रे कुरुक्षेत्रे Okay. You practice that one. Okay. Next, fourth sloka, first pada. अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि Bhimarjuna. There also you are missing Mahapranas. Okay. Next. भीमार्जुनसमायुधि Next, fourth sloka, fourth pada. Fourth pada, you do. युयुधानो विराटश्च द्रुपदश्च महारथः Maharataha, you said previously. Now we will rectify it a little bit. Okay. Okay. Next, 11th sloka, second pada. अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु There also भवन्तः yatha bhaga. Okay. Next, 12th sloka. Many places this Mahapranas only. You take care of that one. Okay. 15th sloka, Dhananjaya also you said Dhananjaya. Okay. Okay. 17th sloka. 17th sloka. Shikhandi cha Maharatha. There also you missed Mahaprana. And 18th sloka. 18th sloka also Prithvi Pate. There also you missed. Okay, many places Mahaprana was missing. Okay, next 14th sloka, first pada, you recited, I think. 14th sloka, first pada. ततः श्वेतैर्हयैर्युक्ते Hayayir, not haye. Tata shvetair hayayir yukte hayai. Okay?
ततः श्वेतैर्हयैर्युक्ते You are saying hayer yukte. Okay. ततः Hayair yukte, that one is. ततः श्वेतैर्हयैर्युक्ते Okay. महति 23rd sloka, first pada. योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः Okay, now you recited correctly. 30th sloka, first pada. गाण्डीवं संसते हस्तात् Previously you said sransate, not in. Okay, little bit. sram, that one is makara. Sramsate. Sramsate. Okay. Okay. Okay, next 31st sloka, third pada. न च श्रेयोनुपश्यामि Previously you missed that dvitvam. Nacha shreyonu, like that you said. It should be nacha shreyonu pashyami. Okay. न च श्रेयोनुपश्यामि Dvitvam should come. Okay. Next 35th sloka, fourth pada. 35th no Fourth pada. अपि त्रैलोक्यराज्यस्य हेतोः किं नो मही कृते Kin, not kim. Hetoh kinnu mahi krite. Okay. अपि त्रैलोक्यराज्यस्य हेतोः किं नो मही कृते No dirgha you are saying. Don't say dirgha. Kinnu mahi krite. Okay. हेतोः किं नो मही कृते In that one anuswara rule. Kinnu mahi krite. Okay. हेतोः किं नो मही कृते Yes. Next 36th shloka, second pada. पापमेवाश्रयेद Second pada baby. Kapiritisya. निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याद् Ka priti syad janardana. Ja is double ja. Ka priti syad janardana. Okay. का प्रीतिः स्याद् जनार्दन You are saying ka priti syad janardana, like that you are saying simply. But it is double ja. Ka priti syad janardana. का प्रीतिः स्याद् जनार्दन Yes. Okay. Next 37th sloka, third pada. स्वजनं Second. हि तस्मान्नारावयं No, the second, what you said is correct. Second line. स्वजनं हि कथं हत्वा You are saying dirgha there, Bagni. Swajanam hi katham hatva. Swajanam hi, you are saying. Okay. Dirgha you are स्वजनं saying. हि कथं हत्वा Yes. स्वजनं हि कथं हत्वा Okay. Next 38th sloka, third pada. कुलक्षयकृतं दोषं Kulakshaya you are saying. Kulakshaya you have to say. Okay. कुलक्षयकृतं दोषं Yes. Okay. कुलक्षय Ksha is a samyukta akshar, so you have to say dvitvam there. Okay. कुलक्षय Next 39th sloka, first pada. कथं न ज्ञेयमस्माभिः There also dvitvam missing, Bagini. Kathan jneyam Okay. कथं न ज्ञेयमस्माभिः Kathan jneyam कथं न ज्ञेयमस्माभिः You practice that one. Okay. Next 39. 41 sloka, third pada. स्त्रीषु दुष्टासु वाष्णेय जायते वर्णसङ्करः Now you recited correctly. 43rd sloka, first pada. दोषैरेतैः कुलघ्नानां Kulaghnanam, Mahaprana.
दोषैरेतैः कुलघ्नानां दोषैरेतैः you are saying. दोषैरेतैः कुलज्ञानाम् Yes. Okay. So that's it, Bhagini. You take care of Mahapranas. Many places, 15th sloka, 17th sloka, 18th sloka, 19th sloka, 23rd sloka, 24th sloka. Everywhere, Mahapranas are missing. Okay. To take care of Mahapranas. Okay. Okay, thank you. Okay, thank you. And she said, Mahapranas, you should take care, okay? A little more stress you can give. Okay. And 9th shloka, 3rd pada, Bhagini. Okay. नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः. That visarga, naha was not heard. Now you recited. Okay. Then 10th shloka, 2nd and 4th pada, Bhagini. बलं भीष्माभिरक्षितं. Rakshitam. Tam or tum? What are you saying, Bhagini? रक्षितं. You had recited Rakshitum. Now you corrected. Okay. Both the places. And बलं भीष्माभिरक्षितं. correct. 31 shloka, 3rd pada. न च श्रेयोनुपश्यामि. न च श्रेयोनु. Ditvam again. न च श्रेयो. न च श्रेयोनुपश्यामि. Correct. जनमाहवे. Correct. Then 35 shloka, 3rd pada. अपि त्रैलोक्यराज्यस्य हेतुः किं नु मही. Hetoh kimnu. To is also dirgha. Hetoh kimnu. हेतोः किन्नु मही कृते. अपि त्रैलोक्यराज्यस्य हेतोः किन्नु मही कृते. Okay. This Kulakshaya, the correction she gave in 38th shloka, no, is the same thing in 39th shloka also. Kulakshaya kritan. Okay. That both the places you have to give ditvam. Both the places you missed. Then 47 shloka, 4th pada. शोकसंविघ्नमानसः. Samvigna. Now it is heard. Earlier you missed that anuswara. Now you gave it. That's it, Bhagini. Dhanyavadaha. Thank you. Namaste, Bhumana Bhagini. Namaste. Yeah. Please start. Yeah. Om Shri Paramatmane Namaha. Shrimad Bhagavad Gita Atha Pratamodhyayah. Prathamodhyayah. Give a little stress on the Mahapranas. Okay. Atha Prathamodhyayah. Arjuna Vishada Yogaha. धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय. सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढन् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्. पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं चमूं व्यूढान् द्रुपदपुत्रेण तव शिष्येन धीमता. अत्र शूरा महेश्वासः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः.
अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम न्यायका मम सैन्यस्य सैन्यार्थान्त ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अनये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्यान्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्यान्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागवमस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं पुरुवृद्धः पितामहः सिंहनादौ विनयोच्चैः शङ्खं दद्मो प्रतापवान् ततः शङ्खाश्च भैर्यश्च गोमुखाः सहस्यैवाभ्यहन्यन्त शशब्दस्तु मूलोद्भवत् ततः श्वेते हयैर्युक्ते महति सन्दने स्थितौ माधवाः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्माव्रकोधरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेव्यश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वेषः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुर्द्रम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावदेतानिरीक्षेऽहं योद्धुकामानवस्थितान् कैमर्या सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेश गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणा प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति तत्र पश्यै स्थितान् पार्थः पितॄनथ पितामहान्
आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखिंस्तथा श्वशुरान् सुहृतश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्टवेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तात् त्वक्चैव परिदह्यते न च शक्नोऽव्यवस्थातुं भ्रमतीव च मे मनः निमितानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राजयं सुखानि च किं नो राजयेन् गोविन्द किं भोगे जीवितेन वाम् येषामर्थे काङ्क्षितं न राज्यं भोगा सुखानि च तयिमेव स्थिता युद्धे प्राणास्तक्त्वा तदानि च आचार्यः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः श्याला सम्बन्धिनस्तथा यते तान् हन्तुमिच्छामि न्यक्नोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किन्नु मही कृते निहत्य धार्तराष्ट्रान् का प्रीतिः स्या जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनन् हि कथं हत्वा सुखिनः स्याम माधव यदप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं कथन्न नयमस्माभिः निवर्तितुं कुलक्षये कृतं दोषं प्रपश्यादिवि जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रद्युष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायेव कुलज्ञानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेते कुलज्ञानां वर्णसङ्करकारकैः उत्स्याधन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासाः भवतीत्युनुशुश्रुषम् अहो बत महत्पापं कृतं व्यवस्थिता वयं यत्र
यद्राजय सुखलोभेन हन्तुं स्वजनमद्युताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रान् रणे हन्युः तन्मे क्षेमतरं भवेत्। संजय उवाच एव मुक्तार्जुनः सङ्केयः रथोपस्थ उपाविशत विसृज्य ससरं चापं शोकसद्विघ्नमानसः। ॐ तत्सदति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। First thing, whenever yakara is coming, no, you are saying it separately. Means rajyam means you are saying rajayam. Oh, Okay. I'll repeat. Visrujya means visrujaya you are saying. So you have to correct that one first. Okay. Yeah, sure. Huh? Yeah. Many mistakes, Bhagini. Oh, Unnecessary dirghas you are saying first. okay. Wherever harasva is there, you are saying it dirgha. And wherever dirgha is there, you are cutting that one. You are making it harasva. Okay. For example, fourth sloka. Fourth sloka, first pada, you recite Bhagini once. That is Atra Shura. Yeah. Atra Shura Maheshvasaha. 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 So you are cutting down that one. Okay. Okay. And 5.2. Fifth sloka, second pada. Fifth one. Purujit Kunti Bhojascha. No, Drishtaketushke Chekizana. After that? You are telling the first one. Drishtaketushchekitanaha. After that? Kashirajascha Viryavan. It is Kashirajascha Viryavan, but you are saying Kashirajascha. You are making it dirgha. Oh, Kashirajascha Viryavan. Kashirajascha Viryavan. Okay. Okay. So like that, one more thing, this one is 16th sloka, second pada. 16. This one, Ananta Vijayam Raja. That one? Next, after that. Nakula. Ananta Vijayam Raja, after that? Nakula Sahadevyascha. No, Bhagini, Ananta Vijayam Raja, after that? Recite after next pada. Ananta Vijayam Raja. Kunti Putro Yudhishthiraha. It is Kunti Putro Yudhishthiraha. You are saying Kunti Putro Yudhishthiraha. You are saying. Okay. You are making it hasva there. Now it's correct. Kunti is dirgha is there. Kunti Putro is there. You are saying Kunti Putro. Okay. Like that, many places. Okay, many mistakes are there, Bhagini. Yeah, I'll practice. Yeah. You have to practice more. Okay. Okay. That first one I said, no, wherever yakara is coming, you are making it separately. Okay. You are saying full ya. Okay. So that also you have to correct it. Okay. So, and bandhun. Sarvan bandhun avastis. 27th sloka, second pada. 27. This one. Tan samikshasya kaunteyah. That one. 27. Sarvan? Sarvan bandhun avasthitan. You are saying bandhun. It is not bandhun. It is bandhun. Da is mahaprana, not ba. Okay. Sarvan bandhun avasthitan. No, sarvan bandhun. You are saying bandhun. Sarvan bandhun avasthitan.
You are saying same thing you are saying, repeating, For Bhagini. B, don't add Mahaprana. For the, you add Mahaprana. Okay, Bandhu. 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 Ba should come out soft. Dhu Okay. should come out with the stress. Mm. Bandhu. Okay. Okay, Bhagini, these are Okay. the general So- corrections. Dirgha, you are saying many places, and you are making hrasvas, dirghas as hrasvas, and yakara you are saying separately. I'll correct. Yeah. So you have to correct it, those Okay. things, and you have to practice. Okay? Okay. Okay, bye. Many places you are missing Ditvam too. Okay. 19th shloka, second pada. 19th. 20th sloka also she missed Dvitvam Bhagini. but I 20th didn't shloka say also she because missed already Ditva. 7. Then, 22nd shloka. Many shlokas actually she missed Ditvam too. Yes, And, Bhagini. huh. Where I So- told many mistakes are there, so she have to practice. 24th shloka, first pada, you missed the Visarga. Can you recite 24th shloka once? Sanjaya Uvacha. That one, 24th. 24. Sanjay Vacha. Eva Mukto Rishikeshah. Now you said Keshaha. You missed that Keshaha. Now you recited. Okay. Then, so similarly, Bhagini, all the you should identify Pranam the. styaktva also pranan you say, she said. Pranam styaktva dhanani cha is there, no? That one pranan she said. So like that many mistakes So are you there. should first identify the hrasvas and dirghas. Okay. Alpa pranas, mahapranas. These four. Go step by step. First, these things you improve for the next chapter. Later on, you can improve the ditvams and other things. Okay. For second chapter, I want you to improve on this. Identify the alphabets. Okay. Thank you. Thank you, Bhagini. Thank you, Dhanyavadaha. Bhagini. Dhanyavadaha. Dhanyavada.